శ్రీమాతపితృభ్యాదుకాభ్యా మహాజనేభ్యో నమో నమ గోమాతృదేవత బిజుమళ్ళ దర్శిని ప్రేక్షక మహాశయులకి సుస్వాగతం ఈ స్తోత్రాన్ని ప్రతినిత్యము పారాయణం చేయటం వల్ల శత్రువులను జయిస్తాము ఆయురారోగ్య అభివృద్ధి కలుగుతుంది సద్బుద్ధి ప్రాప్తిస్తుంది మనస్సు ప్రశాంతంగా ఉంటుంది ఆయురారోగ్యాలతో సుఖ సంతోషాలతో ఉంటాము మంచి జ్ఞానం కలుగుతుంది శ్రీరామచంద్ర ప్రభు యొక్క అనుగ్రహము కలుగుతుంది श्री राम रक्षा स्त्रोत्र अस्य श्री राम रक्षा स्त्रोत्र मंत्र बुध कौशिक श्री सीता रामचंद्रो देवता अनुष्टुप छंद सीता शक्ति श्री हनुमान की श्री रामचंद्र प्रीत्यर्थे राम रक्षास्तोक्तजपे विनियोगः ध्यानम् ध्यायेदाजानुबाहुम् धृतशरधनुषम् बद्धपद्मासनस्थम् नवकमल वासोऽवसानम् नवकमलदलस्पर्धितनेत्रम् प्रसन्ननम् वामाङ्कारूढ सीतामुखकमल मिलल्लोचनम् ీరగాభమలకారదీత దరు జామ రామచంద్ర స్త్రం చరిత రఘునాథస్ శకటి ప్రవిస్తరేమక్షరం పుంసా మహాపాతక నాశనం ధ్యా నీలోపల శ్యామ रामम् राचीवलोचनम् जानकी लक्ष्मणोपेतम् जटा सासितो न धनुर्बाण पानिम् नक्तम् स्वलीलया जगत्त्रातुम् आविर्भूतं अजम् विभुं। रामरक्षाम् पठेत्राज्ञः पापग्नीम सर्वदा मजा शिरो मेरा धवपातु फालन दजरथात मजह कौजल ये जो दृशोपातु विश्वामित्र प्रिय श्रुति घ्राणम पातु मखत्रादा मुखम सौमित्रि वत्सला जिह्वां विद्या निधि पातु कंठम भरद वंदिता स्कंधौ दिव्यायुध पातु भुजौ भग्ने जगार्मुकः करौ सीतापतिः पातु हृदय जञ्जामदज्ञजिते मध्यम पातु खरत्वमसि नाभिं जां भवदाश्रय सुग्रीवे पातु सक्षिनी हनुमत् प्रभु ऊरु रघुत्तम पातु रक्ष कुल विनाशकृत जानुनी सेतु कृपपातु जङ्घे दश पादौ विभीषण श्रीदः पातु रामोऽखिलम् वपुः एताम् रामबलोपेता रक्षाम् रक्षां सुकृती पठेत् सचिरायुः सुखी पुत्री विजयी विनयी भवेत् पातालभूतलव्योम चारिण शिण न द्रशुम विश्कास्ते रक्षित राम नाम्रेतिमचंद्रेतिम नरो ना न ना लिप्यते पाप मुक्ति मुक्ति जगज्जत्रेण

आदिशिष्टवान्यथा स्वप्ने राम रक्षामि माम् परः तथा लिखितवान् प्रातः प्रबुद्धो बुधौशिकः आरामः कल्पवृक्षाणाम् विरामः सकलापदाम् अभिरामस्त्रिलोकानाम् राम श्रीमाञ्चन प्रभुः तरुणौ रूप सुकुमारौ महाबलौ पुण्डरीक विशालाक्षौ क्षीरकृष्णाजिनाम्बरौ फलमोलाशिनो दान्तौ तापसौ ब्रह्मचारिणौ पुत्रौ दशरथस्यैतौ भ्रातरौ रामलक्ष्मणौ शरण्यौ सर्वसत्त्वानाम् श्रेष्ठौ सर्वधनुष्मताम् रक्षः कुलनिहन्तारौ प्रायेताम् नो रघुत्तमौ आत्मसज्य धनुषा विशुस्पृशावक्षया सुगनिषङ्गिनौ रक्षणाय मम राम लक्ष्मणावग्रदः पथि सदैव गच्छदा सन्नद्धः खड्गी खद्गी शापबाणधरो युवा गच्छन् मनोरथोऽस्माकम् रामः पातु स लक्ष्मणः रामोद्श रथिशूरो लक्ष्मणानुचरो बली काकुत्स पुरुष पूर्णः कौसल्ये यो रघुत्तमः वेदांत वेद्यो यज्ञेशः पुराण पुरुषोत्तमः जानकी वल्लभ अप्रमेय पराक्रमः इत्येतानि जपन् नित्यं मद्भक्त्या श्रद्धयान्विता अश्वमेधाधिकं पुण्यं संप्राप्नोति न संशयः रामं दुर्बाद लश्या पद्मा सीतवाचस स्तुवि नाम ने संसारी नो नर राम लक्ष्मण पूर्वज रघुवर सीतापति सुंदर कारुणाणव गुण निधि राजेन्द्रमुम् सत्यसन्धमुम् दशरथतनयम् श्यामलम् शान्तमूर्तिम् वन्दे लोकाभिरामम् रघुकुलतिलकम् राघवम् रामनारिणि रामाय रामभद्राय रामचन्द्राय मेधसे रघुनाथाय नाथाय सीताया पद नम श्री राम राम लघुनंदन राम राी रम राम भरताग्रज राम राम रण राम राी रम राम चरण भव राम राम श्रीराम चंद्र चरण मनसा स्मरा श्रीराम चंद्र चरण वचस श्री श्रीरामचन्द्र चरणौ रजानमामि श्रीरामचन्द्र चरणौ शरणम् प्रपद्ये माता रामो मत्पिता रामचन्द्रः स्वामी रामो मत्सखा रामचन्द्रः सर्वस्वं मे रामचन्द्रो दयालुः नान्यं जाने नान्यञ्जानेनैव जाने न जाने

ചിതേന്ദ്രിയം ബുദ്ധിമതാം ചിത്തെമ്യം ബുദ്ധിമുട്ടത്മജമ്യം വാനരൂഥ ശ്രീരാമദൂതം ശരണം പ്രപദ്യേ കൂജന്തം രാമരാമേതി മധുരം മധുരാക്ഷരം आरत्य कविता शाखा वंदे वाल्मीकि कोकिलम आपदाम पहरतारम दातारं सर्वसंपदा लोगाभिरामं श्री रामं भूयो भूयो नमाम्यहं भर्जनम भव बीजानां अर्जनं सुखसंपदां तर्जनम यमदूतानां राम रामेति गर्जनम् रामो राजमनिस्तदा विजयते रामम् रमेशम् भजे रामेणाभिहता निशाचरचमो रामाय तस्मै नमः रामान्नास्ति पराजनम् परतरम् रामस्य दासोऽस्म्यहम् रामे चित्तलयस्तदा भवगुमे भोराम ममुद्धर श्री राम राम रामेति गमे रामे मनोरमे सहस्त्र नाम वत्तुलयम राम वरानने श्री राम स्तोत्रं संपूर्णम् जय श्री श्रीसीता रामचन्द्र चरणारविंदा नमः लोका समस्त सुखिनो भवन्तु